ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। अद्य अस्मिन् चर्चासत्रे भवतां सर्वेषां हार्दम् अभिनन्दनम्। इदानीं लघुसिद्धान्तकौमुद्यान्तर्गतम् अजन्त पुल्लिङ्गप्रकरणे चर्चा प्रचलति। तत्र हे राम इति रूपसिद्धिः इदानीम् अपेक्ष्यते। रामः रामौ रामाः इति प्रथमा विभक्तौ जातम्। इदानीं हे राम अत्र किमस्ति? राम तत्र सम्बुद्धौ अपि एकवत् भवति। प्रथमा विभक्ति एव तत्र सम्बुद्धौ आगच्छति। तथैव यथा प्रथमा विभक्तौ प्रथमा विभक्ति अस्ति, सम्बोधनेपि प्रथमा एव भवति। एष नियमः अपि अस्ति। इदानीं हे राम, हे सामान्यतया हे भो अरे इत्यादि एतेषां शब्दानां एतेषां तत्र पूर्वप्रयोगः भवति संबोधने प्रायः। तो हे राम इति संबोधनविवक्षायां प्रथमा एकवचने सु आगच्छति। हे राम सु। तर्हि अत्र किं भवति? हे राम सु अत्र अनुबन्धलोपे कृते हे राम स इति अस्ति। तो एकवचनं सम्बुद्धि, तो एकवचनं सम्बुद्धिसंज्ञं भवति। सु इत्यस्य सम्बुद्धिसंज्ञा अस्ति। अथ च राम इत्यस्यापि यस्मात् प्रत्ययविधिस्तदादि प्रत्ययिङ्गम् इति सूत्रेण अङ्गसंज्ञा। यस्मात् प्रत्ययविधिः तदादि प्रत्ययिङ्गं यः अभवत्, तो अस्य तथैव अर्थः अस्ति सामान्यतया। तो यस्मात् प्रत्ययविधिस्तदादि प्रत्ययिङ्गं, जो प्रत्यय जिस शब्द से विधान किया जाता है वह शब्द आदि में है, जिसके ऐसा शब्द स्वरूप उस प्रत्यय के परे होने पर, अर्थात सु का सा जो है उससे पूर्व में जो राम है उसकी अंग संज्ञा होगी। अंग संज्ञायाः फलं किम? तर्हि अंग संज्ञायाः फलमस्ति तत्र एङ् ह्रस्वात् सम्बुद्धेः। किमस्ति सूत्रम्? एङ् ह्रस्वात् सम्बुद्धे एगन्तात् ह्रस्वान्तात् च अंगात् हल लुप्यते। एङन्त से और ह्रस्व से, तो अंग अत्र राम अस्ति। अत्र एङन्त तो नास्ति, परं ह्रस्वान्त अस्ति राम, अकारान्त ह्रस्व अकारान्त, अतः तादृक् अंग अस्ति राम। तस्मात् परे यः हल विभक्तेः हल सम्बुद्धि संज्ञकं यत् हल, तो सम्बुद्धि संज्ञा स इत्यस्य अभवत्। सु इत्यस्य तत्सम्बन्धी सकारः, तस्य लोपः अभवत्। तो हे राम इति रूपसिद्धिः। तथैव अन्यत्र हे रामौ, तो रामौ अत्र सु औ, तत्र सम्बुद्धि एकवचनम् एव भवति। अत्र तो तथा नास्ति, हलपि नास्ति। अतः हे राम औ अत्र सु औ यस् प्रथमा द्विवचन विवक्षायाम् औ, ततः राम औ इति अस्ति। अत्र किं भविष्यति? तथैव यथा रामौ इत्यस्य सिद्धिः आसीत् तथैव अत्रापि भविष्यति। तो रामौ अत्र तथा यथा रामौ तथा हे रामौ, तथैव यथा रामाः तथैव हे रामाः, अनन्तरम् आगच्छति रामम्। राम शब्दात् प्रातिपदिकात्, राम शब्दस्य व्युत्पत्तिपक्षे कर्तृसमासाश्च इति सूत्रेण प्रातिपदिक संज्ञा, अव्युत्पत्तिपक्षे भवति चेत् अर्थपदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञायां सत्यां राम अम् इति अभवत्। राम अम् इति अभवत्। तर्हि अत्र किं भवति? राम अम् इति भवति चेत् अत्र अकसवर्णे दीर्घ इति सूत्रेण दीर्घे प्राप्ते सवर्ण दीर्घ परम सूत्रम् आगच्छति, तं प्रबाद्य
अमि पूर्वः किमस्ति अमि पूर्वः अमि पूर्वः इति सूत्रेण किं भवति पूर्वरूप एकादेशः भवति यदि अकोम्यचि अमि पूर्वः इति यत् सूत्रस्य अर्थः अस्ति अमि यत्र अस्ति सप्तम्यन्तम् अमीति कथमस्ति सप्तम्यन्तं पदम् पूर्वः इति प्रथमान्तम् तो अमि पूर्वः द्विपदमिदं सूत्रम् अत्र अकः इति अकः सवर्णे दीर्घः इति सूत्रात् अक इति पदस्य अनुवृत्तिः एको यणचि इति सूत्रतः अचि इति पदस्य अनुवृत्तिः अनेन प्रकारेण एकः एकः पूर्वपरयोः इति सूत्रस्य अधिकारः अत्र वर्तते अतः अस्य सूत्रस्य अर्थः अस्ति अमि पूर्व इति सूत्रस्य अक से अम संबंधी अच के परे होने पर पूर्व और पर के स्थान में पूर्व रूप एकादेश होता है। तो अच अकोम्यचि अक से अम संबंधी अच परे हो तो सामान्यतया अस्य अर्थः अस्ति अक अस्ति कुत्र राम इत्यत्र मकारोत्तरवर्ती यकारः और अम संबंधी यकार अस्ति एव ततः परम अतः तत्र पूर्वरूप एकादेशः भवति पूर्वरूप एव तिष्ठति पररूप न भवति पररूपस्य तथा सत्ता न भवति तदनुगुणं किमपि न भवति अतः पूर्वस्य सत्ता भवति चेत् राम मकारस्य अकारस्य तत्र सत्ता लुप्यते अम इत्यस्य अकारः आगच्छति तो रामम् इति पूर्वरूपे कृते तथैव रामौ इति राम शब्द द्वितीया द्विवचन विवक्षायाम् औट् इति आगतं तो राम औ स्वरूपाणाम् एक शेष एक विभक्तौ इति सूत्रेण तत्र किं भवति राम औ एक एव शिष्यते तो राम औ इति जाते सति तत्र राम औ इति जाते सति तो राम औ इति अस्ति अत्र किं भवति अत्र राम औ इत्यत्र वृद्धिरेचि इति सूत्रेण वृद्धिः प्राप्यते सामान्यतया राम औ इत्यत्र वृद्धिः प्राप्यते परं तत्र सूत्रम् आगच्छति यद्यपि वृद्धि प्राप्यते परं तत्र एवं चिन्तनीयम् अत्र राम औ अस्ति प्रथमयोः पूर्वसवर्णः पूर्वं तु अयं इदं सूत्रम् आगच्छति अकः प्रथमा द्वितीययोः अचि अक से परे अर्थात राम इत्यत्र मकारोत्तरवर्ती यकारः अक प्रत्याहारान्तर्गते अस्ति अतः ततः परम प्रथमा द्वितीययोः अचि प्रथमा विभक्ति और द्वितीया विभक्ति संबंधी अच परे हो तो उसको पूर्व सवर्ण दीर्घ एकादेश होता है तो प्रथमयोः पूर्व सवर्णः इति सूत्रेण तत्र राम औट् इत्यत्र पूर्व सवर्ण दीर्घे द्वितीया संबंधी अच अस्ति औट् इत्यतः औ तत्र अनुबन्धलोपे कृते औ शिष्यते परम तत्र सूत्रम् आगच्छति नादिचि तो नादिचि इति सूत्रेण किं भवति इदं सूत्रं कथयति अवर्णात् परे यदि इच् प्रत्याहारी वर्णः कश्चन अस्ति चेत् तत्र प्रथमयो पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण दीर्घ न भविष्यति निषेधे कृते पुनः वृद्धिरेचि इत्यनेन वृद्धि कृते रामौ इति भवति अत्र एवं चिन्तनीयम् अत्र प्रथमयो पूर्वसवर्ण इति सूत्रेण पूर्वसवर्ण दीर्घे प्राप्ते नादिचि इति सूत्रेण निषेधे कृते पुनः वृद्धिरेचि इति सूत्रेण वृद्धौ कृतायां रामौ इति सूत्रम् इति पदम् इति रूपं सिद्ध्यति अनेनैव प्रकारेण अग्रे किमस्ति रामौ रामान् किं भवति रामान् रामः रामौ रामा रामं रामौ रामान् रामान् इत्यत्र किं भवति ततः अस्तु अग्रे यामः सूत्रम् आगच्छति पुनः लशक्वतद्धितेः इति कथं किं करोति
एतत् सूत्रेण इत्संज्ञा भवति। येषां तद्धितवर्ज प्रत्ययाद्याः लसकवर्गाः इतः स्युः। तो तद्धित वर्ज प्रत्ययाद्याः, तद्धित को छोड़कर जो प्रत्यय के आदि, प्रत्यय में आदि में स्थित ल लकार और स अर्थात तालव्य शकारः और कवर्गाः, तो ल श कवर्ग एतेषाम् इत्संज्ञा भवति। प्रत्यय के आदि में जो स्थित ल श कवर्ग उनकी संज्ञा करने वाला ये सूत्र है। तो अग्रे आगच्छति तस्मात् शशो नः पुंसि। तस्मात् अर्थात पूर्व सवर्ण दीर्घात् परो यह शशः सः तस्य नः स्यात् पुंसि। पूर्व सवर्ण दीर्घ से परे जो सस सु औजस अम औ सस सस संबंधी जो सकार, सस के अंतिम सकार यानी दंत सकार, उसको न होता है पुल्लिंग में। पुल्लिंग में ही करेगा, स्त्रीलिंग और नपुंसकलिंग में नहीं करेगा ये। तो इस प्रकार से अग्रिम सूत्रम अस्ति अट उपवांग नुम व्यवायिपि। अट कवर्ग पवर्ग आंग नुम एतैहि व्यस्तैहि यथा संभवं मिलितैश्च व्यवधानेपि रसाभ्यां परस्य नस्य न स्यात् समानपदे इति प्राप्ते। तो सर्वप्रथम इदं सूत्रमस्ति अट् कुप्वांग नुम व्यवायिपि। तो अट् कुप्वांग नुम व्यवायिपि अत्र अस्ति अट् कवर्ग पवर्ग आंग नुम। तो अट् प्रत्याहारी वर्ण, कवर्ग जानन्ति, पवर्ग आंग उपसर्ग और नुम, इनके व्यवधान होने पर भी यदि रेफ और शकार के बाद ना हो तो ना हो जाता है समान पदे। यदि समान पद हो तो पदान्तस्य नस्य नो न स्यात्। पदान्तस्य इति सूत्रम कथयति। पदांत में नकार को नकार नहीं होता है, तेन निषेधः भवति। इदानीम् अस्माकम् अस्ति राम शब्द। तो राम द्वितीया बहुवचन विवक्षायां राम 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 कथयतु यत्किमपि सस्। बहुवचन विवक्षायां द्वितीया विभक्तौ बहुवचन विवक्षायां सस् प्रत्ययागता सस् विभक्ति। अतः परम किं भवति लसक् व तद्धितेः। तत्र पूर्वं राम राम इति अस्ति, स्वरूपाणाम् एक शेष एक विभक्तौ इति सूत्रेण समान रूपम् अस्ति राम राम राम। अतः एक एव शिष्यते, अन्ये सर्वाणि लुप्यन्ते, सर्वे शब्दाः अन्ये लुप्यन्ते। तो राम सस् अस्ति, ततः किं भवति लसक् व तद्धिते। प्रत्ययस्य सस् इति प्रत्ययः तस्य आदि तालव्य शकारः तस्य शकारस्य इत्संज्ञायां तस्य लोपः इति लोपे कृते राम अस इति जातम्। ततः किं भवति राम अस इति जाते किं भवति प्रथमयोः तो किं भवति अत्र पूर्वसवर्ण दीर्घः भविष्यति। राम अस अस्ति न, अत्र रामान् इति अस्माकं सिद्धिः अस्माभिः करणीया। अतः अत्र किं भवति प्रथमयोः पूर्वसवर्णः अत्र प्रथमा सम्बन्धी प्रथमयोः पूर्वसवर्ण दीर्घः इति भविष्यति। प्रथमयोः पूर्वसवर्णः अस्य सूत्रस्य अर्थः भवन्तः ज्ञातवन्तः। अतः अनेन सूत्रेण किं कृतं पूर्वसवर्ण दीर्घे कृते रामास् इति जातं। ततः किं भवति तस्मात् शशो नः पुंसि एतत् सूत्रम् आगच्छति। तस्मात् शशो नः पुंसि। यद्यपि लसक् व तद्धिते इति कृतम्, अनन्तरं तस्मात् शशो नः पुंसि अनेन तस्मात् कृतपूर्वसवर्ण दीर्घात्। तो तस्मात् इत्यत्र तस्मात् पंचम्यन्तम् अस्ति, शशः इति षष्ठ्यन्तम् अस्ति, न प्रथमान्तं, पुंसि सप्तम्यन्तम्। तो अनेकपदमिदं सूत्रम् अस्ति। अत्र किं भविष्यति तस्मात् शशो नः पुंसि। तस्मात् पूर्वसवर्ण दीर्घात् परो यः शशः पूर्णसवर्ग दीर्घात्र जातः। अनन्तरं ततः परं यः सस् संबंधी शकार अस् इत्यत्र तन्त शकार।
तत् स्थाने नः भवति, नादेशः भवति पुल्लिंगे। तो रामास इति आसीत्, तो रामान् इति जातम्। इदानीं सूत्रम् आगच्छति रामान् इत्यत्र अट्कुप्वाङ् नुम् व्यवायि, नुम् व्यवायिति। अस्य सूत्रस्य अर्थः अस्ति अट् च कुश्च पुश्च आङ् च नुम् च तेषामितरेतर द्वन्द्वः भवति, अतः अट्कुप्वाङ् नुमः। और अट्कुप्वाङ् नुमः अट्कुप्वाङ् नुम् भीः व्यवायः, अट्कुप्वाङ् नुम् भीः व्यवायः इति अट्कुप्वाङ् नुम् व्यवायः, अट्कुप्वाङ् नुम् व्यवायः। तो अट्कुप्वाङ् नुम् व्यवायेपि, तो तस्मिन् अट्कुप्वाङ् नुम् व्यवायेपि, तो एवमस्ति अट् च कुश्च पुश्च आङ् च नुम् च। तो अट् अ इ उ रि ऋ ए ओ ऐ औ ह य व र इमे वर्णाः। कथं रेफ यदि पूर्वं रेफ भवति अथवा मूर्धन्यषकारः भवति, तदनन्तरं यः नकारः तस्य स्थाने णकारः भवति। अस्य सूत्रस्य एतावदेव अभिप्रायः, एतदर्थमेव एतत् सूत्रम् अस्ति। नकारस्य स्थाने णकारः करोति, कदा करोति? रेफ शकाराभ्यां परे। पूर्वं यदि रेफ अथवा मूर्धन्य शकार, यथा अत्र रामान् अस्ति, अत्र पूर्वं रेफ अस्ति, परम् एवं चिन्तनीयं कथं भवति रेफात् परे। तो र से परे ना नहीं है, यहाँ र से परे क्या क्या है? आ है, माँ है, फिर आ है, तब फिर कहीं ना है। तो इसको नाकोना कैसे प्राप्त होगा इस सूत्र से? तो ये कहता है अश्च अकार हो, यदि रेफ और नकार के बीच में अट हो, आ ई उ री ली ए ओ ऐ औ ह य व र, इन वर्णों का यदि व्यवधान हो तो रा से परे नाकोना हो जाएगा। और बोले पवर्ग हो, पाफा बाभा माँ हो, तो यहाँ रामायण में अट भी है और पवर्ग भी है। बोले एक का हो या किसी सारे में इनमें से किसी का भी, कितने का भी व्यवधान हो तो नाको ना हो जाएगा। तो यहाँ रामायण में नाको णा की प्राप्ति हुई अट्कुप्वाङ् नुम् व्यवायेपि से। परम सूत्रम् आगच्छति णो नः पदान्तस्य, पदान्तस्य इति सूत्रम् आगतम्। पदान्तस्य इति षष्ठ्यन्तम्। इस सूत्र में रसाभ्याम नोणः समान पदे से नः और णः की तथा न भू पू कमी गमी प्याई वेपाम, इस सूत्र से ना की अनुवृत्ति आती। तो पदांत नकार को णत्व नहीं होता है। अनेन कथितम, यदि पद के अंत में, तो पदान में ना, रामान् इत्यत्र पदान्तत्वम् अस्ति। कथम अस्ति? सुबन्तम् अस्ति, तथा सुप्तिगन्तं पदम् पदान्तत्वम् अस्ति। अतः अनेन सूत्रेण कथितं यत् अट्कुप्वाङ् नुम् व्यवायेपि एतत् सूत्रं पदान्ते न प्रवर्तते। अतः रामान् इत्यस्य सिद्धि संजाता। इदानीं रामेण किं? रामेण राम शब्दात् प्रातिपदिकात्, राम शब्दात् प्रातिपदिक संज्ञा कृता। प्रातिपदिक संज्ञानन्तरं किमस्ति? तृतीया विभक्ति एकवचन विवक्षायां टा इति आगतम्। किम् आगतम्? टा विभक्ति। सु औजस् अम् औसस् टा इति आगतम्। टा रामटा इति अस्ति। अत्र किम् अस्ति? राम टा इति स्थितौ किं सूत्रम् आगतम्? टा ङसि ङसामि नात्स्या, टा ङसि ङसामि नात्स्या, एतत् सूत्रम् आगच्छति। तो टाङसि ङसामि नात्स्या इति सूत्रं कथमस्ति? किं कथयति? अत्र एवं चिन्तनीयं। तो टाश्च ङसिश्च ङश्च तेषाम् इतरेतर द्वन्द्वः। टाङसि ङसः तेषां, टाङसि ङसाम्। इनश्च आच्च स्यश्च तेषाम् इतरेतर द्वन्द्वः इनात्स्याः। इनश्च आच्च
तस्यश्च इति इनात्स्याः। तो टाङ्गसिङ्गसाम् इति षष्ठ्यन्तम्, इनात्स्याः इति प्रथमान्तम्, द्विपदमिदं सूत्रम्। टाङ्गसिङ्गसाम् इनात्स्याः इति सूत्रम्। तो टाङ्गसिङ्गसाम्, टा के स्थान में इन होता है, क्रमशः भवन्ति टाङ्गसिङ्गसाम्, और इन आत्स्याः, तो टा स्थाने इन भवति और ङसि स्थाने आत् भवति और ङस् स्थाने स्या भवति। अदन्तात् कदा भवति? अदन्तात् टादीनाम् इनादया स्युः। अकारांत प्रातिपदिक से परे यदि टा ङसि ङस् ये विभक्तियां हुई हैं तो इनकी जगह क्रमशः इन आत् और स्या एते आदेशाः भवन्ति। अत्र राम इत्यत्र टा आगतम्, तो राम इत्यत्र टा आगतम्, तर्हि अत्र किं भविष्यति? तो अत्र राम इत्यत्र यद्यपि चुटु इत्यनेन टकारस्य संज्ञा प्राप्ता, तो राम इत्यत्र चुटु इत्यनेन टकारस्य संज्ञायां तस्य लोपायति, लोपे कृते सति राम आ इति अवशिष्यते। तो राम आ इति अवशिष्यते। तो अत्र सूत्रम् आगच्छति टा ङसि ङसामि नात्स्या। अनेन सूत्रेण ट इत्यस्य स्थाने तो टा संबंधी आ अस्ति, विभक्ति संबंधी एव अस्ति, टा इत्यस्य स्थाने एव आ शिष्यते। अतः टा संबंधी यत् कार्यं तत् कार्यम् आ इत्यस्य स्थाने भविष्यति। अतः आ इत्यस्य इन इति जाते, इन इति जाते इन इत्यत्र किं भवति? एते आदेशाः इन आत् स्याः। इन इति नकारान्तं नास्ति, अकारान्तम् अस्ति आदेशः। अतः राम इन इति अभवत्। अत्र आद्गुणः इति सूत्रेण गुणे कृते रामेण किं भवति? रामेण। अत्र अट्कुप्वाङ् व्यवायेपि इति सूत्रेण नकारस्य स्थाने णकारे कृते रामेण। अत्र पदान्तं नास्ति, अत्र पदान्ते तो अकारः अस्ति, अतः पदान्त अकारात् पूर्वमस्ति णकारः नकारः। अतः नकारस्य स्थाने अत्र आगच्छति सूत्रम् अट् उपवांग नुम व्यवायेपि। रेप से परे यदि अट का वर्ग पवर्ग आंग और नुम इनका व्यवधान हो तो न तो भी ना को ना हो जाता है समान पद में। तो समान पद है रामेण। अत्र किमस्ति? रा है, रा के बाद रेफात् परमस्ति आकारः, तत् अट् प्रत्याहारे आगच्छति, तस्य व्यवधानः मान्यः। तत्र तस्य व्यवधाने सति अपि रेफता परे यः नकारः तस्य णत्वं भवति। अनन्तरं मकारः आगतः, मकारः पवर्गे अस्ति, पवर्गस्य व्यवधाने सत्यपि नकारस्य स्थाने णकारः भविष्यति। तथैव इकारः, तत्र किमस्ति? रामेण यदि एकारः अस्ति तदपि अट् प्रत्याहारे अस्ति, इन इति अत्र इकारः तदपि अट् प्रत्याहारे अस्ति। अतः यदि एतेषाम् अट् कवर्ग पवर्ग आंग और नुम एतेषां मिलित्वापि व्यवधानं भवति, रेफात् परं यद् नकार रेफ नकारयोः मध्ये अट् भवति, कवर्ग भवति, पवर्ग भवति, आंग भवति, नुम भवति, तदापि नश्यणत्वं भवति। अतः कुप्वांग नुम व्यवायेपि इति सूत्रेण णत्वे कृते रामेण इति सिद्धम्। अनन्तरं राम शब्दात् प्रातिपदिकात्, प्रातिपदिक संज्ञा कृता, प्रातिपदिक संज्ञानन्तरं तृतीया द्विवचन विवक्षायां राम रामभ्याम् इति आगतम्। तृतीया द्विवचन विवक्षायां राम राम अस्ति न, सु औजस् अम् औजस् टाभ्यां भिस्, तो भ्याम इति आगतम्। तो राम राम भ्याम अस्ति, स्वरूपाणाम् एक शेष एक विभक्तौ इति सूत्रेण
तत्र एक एव शिष्यते समान रूपम अस्ति राम रामता राम इति अवशिष्यते तो रामभ्याम इति जातम्। तो रामभ्याम इत्यत्र किं जातम्? तो सूत्रम् आगच्छति सुपि च। किमस्ति सूत्रम्? सुपि च। सुपि च अनेन किं भवति? तो सुपि च इति सूत्रं सुपि इति सप्तम्यन्तम् अस्ति, च इति अव्ययपदमस्ति। अत्र अतो दीर्घो यञ् इति सूत्रात् दीर्घस्य अनुवृत्ति दीर्घ इति पदस्य अनुवृत्ति अङ्गस्य अधिकारः तत् प्रचलति एव। तर्हि सूत्रस्य अर्थः भवति ययादौ सुपि अतोऽङ्गस्य दीर्घः। अत्र यस्मात् प्रत्ययविधि तथादि प्रत्ययिङ्गम् इति सूत्रेण राम इति अङ्गसंज्ञकम् अस्त्येव। तो ययादि सुपि परतः तत्र किमस्ति? भ्याम् यय प्रत्याहारः अस्ति। तो यय प्रत्याहारान्तर्गतं भकार आगच्छति। य व र ल य म ङ ण न झ भ झ है ना, झ भय तो भकार अत्र आगच्छति। तो ययादि सुपि अस्ति भ्याम, तत्परतः अदन्त अंगस्ति राम है ना, तस्य राम इत्यत्र अकारस्य दीर्घः भविष्यति। तो रामाभ्याम इति रूपसिद्धिः। अनेनैव प्रकारेण रामैः किं सिद्धं? रामैः। तो राम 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 शब्दस्य प्रातिपदिक संज्ञायां तृतीया बहुवचन विवक्षायां भिस् इति विभक्ति आगता। भिस् इति तो भिस् कृते सति राम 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 भिस् स्वरूपाणाम् एक शेष एक विभक्तौ इति सूत्रेण एक एव शिष्यते, अतः राम भिस् इति जाते। तो राम भिस् इति जाते तत्र किं भवति? अत्र अतो भिस् ऐस् इति सूत्रम् आगतम्। राम भिस् अस्ति न, अत्र अतो भिस् ऐस्। अत्र किमस्ति? अतो भिस् ऐस् इति सूत्रमस्ति अनेकाल सित् सर्वस्य रामैः। अत्र किं भवति? तो अने अतो भिस् ऐस् अदन्त अत्र अस्य अर्थः एवम् अस्ति अतः इति पंचम्यन्तम् और भिषः इति षष्ठ्यन्तम् ऐस् इति प्रथमान्तम्। तो त्रिपदमिदं सूत्रम् ह्रस्व अकारांत अंग से परे भिस् के स्थान में ऐस आदेश करने वाला ये सूत्र है। तो ह्रस्व अकारांत अंग से परे अंग संज्ञा यस्मात् प्रत्यय विधिस् तदादि प्रत्ययिङ्गम् इति सूत्रेण राम इति शब्दस्य अभवत्। तो राम अदन्त अंग अस्ति, अकारांत अंग अस्ति। तर्हि अनेन अस्मात् परतः यः भिस् प्रत्ययः तस्य स्थाने ऐस् आदेशः अनेन सूत्रेण विहितः। तो किं भवति? तो राम भिस् इति स्थाने ऐस् कृते राम ऐस् इति जाते। अनन्तरं किमस्ति? अत्र राम ऐस् अस्ति, अत्र तो वृद्धिरेचि इति सूत्रेण वृद्धिः स्यात्। तो राम ऐस् इति सूत्रेण वृद्धिरेचि से वृद्धि अभवत्। तो अत्र वृद्धि कृते सति रामैस् इति अभवत्। अकारात् परमस्ति ऐ, तस्य स्थाने वृद्धिरेचि इति सूत्रेण वृद्धि कृते रामैस् सस्जुसो रु इत्यनेन सस्य रुत्वे कृते अनुबन्धलोपे खर्वशानयोः विसर्जनीया इति सूत्रेण रेफस्य विसर्गे कृते रामैः इति रूपं सिद्ध्यति। तथैव श्यामैः बालकैः कृष्णैः राकेशैः राघवैः आचार्यैः यत्किमपि कर्तुं शक्नुमः। तो रामैः अनेन प्रकारेण अग्रे अस्ति रामाय। किमस्ति? रामाय। तो राम शब्दात् प्रातिपदिक संज्ञायां सत्यां ततः चतुर्थी एकवचन विवक्षायां ङे भ्यां भ्यस् अस्ति, चतुर्थी एकवचन विवक्षायां ङे इति विभक्ति आगच्छति। तो राम ङे इति जाते, राम ङे इति जाते तत्र सूत्रम् आगच्छति ङेर्यः। किमस्ति सूत्रम्? ङेर्यः। अतोङ्गस्य अतोङ्गात् परस्य ङेर्यादेशः, अतोङ्गात् परस्य ङेर्यादेशः अदन्त अंग से परे
ङे को या आदेश होता है। अतोंगात् परम ङेति स्थाने यकार आदेशः। यकारः यकारः अकारान्त आदेशः अस्ति, न तु यकारान्त आदेशः इति चिन्तनीयम्। तो ङेः स्थाने य भवति, तो राम इत्यत्र किं भवति? तो रामाय इति अस्माकं भवेत्। तो राम ङे इति अस्ति, तस्य ङेति स्थाने तो राम ङेर् यः इति अस्ति। यद्यपि यत्रापि लसक्व तद्धिते इति सूत्रेण ङकारस्य प्रत्ययादि अस्ति, तो लसक्व तद्धिते तद्धित भिन्नमपि अस्ति, अतः ङकारस्य स्थाने ङकारस्य इत्संज्ञायां प्राप्तिः भवति। परम् अत्र ङेर्यः इति सूत्रं साक्षादेव कथयति, ङेः स्थाने भवति। अतः अत्र किं भवति? ङेर्यः इति सूत्रेण ङे इति तं प्रपाद्य एतत् अनेन सूत्रेण ङेः इति साक्षादेव अस्य स्थाने यकारादेशे कृते। तो तथा किं भवति? अनेन ङेर्यः एतत् सर्वं ङेः इति षष्ठ्यन्तं, यः इति प्रथमान्तं द्विपदमिदं सूत्रमस्ति। अतो बस् ऐस्य अतः कियनुति यत्र आगच्छति अंगस्य अधिकार अस्ति, तो अनेन सूत्रेण राम ङे के स्थान में यकारादेश संपूर्ण के स्थान में ङिदादेश अनेकाल्सित सर्वस्य संपूर्ण के स्थान में भवति। अतः आदेश स्थानी के समान होता है, किंतु यदि स्थानी संबंधी अल को आश्रय लेकर कोई विधि अत्र सूत्रम आगच्छति, इदं स्थानिवदादेशो नल विधौ। किं भवति? स्थानिवदादेशो नल विधौ, स्थानिवत् इति अव्ययपदम्। तो अत्र ङेर्यादेशः अस्ति, ङे इत्यस्य स्थाने यादेशे कृते राम या इति स्थितिः अभवत्। तर्हि राम या इत्यवस्थायां सूत्रम् आगच्छति स्थानिवदादेशो नल विधौ। स्थानिवदादेशो नल विधौ आदेशः स्थानिवत् स्यात्, न तु स्थानी अलाश्रय विधौ इति। स्थानिवत्वात् सुपिचेति दीर्घः। तो आदेश स्थानिवत् होते हैं लेकिन अल विधि में नहीं। तो वर्ण मात्र विधि में ऐसा नहीं होगा। स्थानिवद भाव का तात्पर्य है स्थानी के जैसा भाव होना। जैसे जो भी हो, अत्र किमस्ति? सुपिचा इति सूत्रमस्ति। सुपिचा सूत्रं कथयति ययादौ सुपि अतोंगस्य दीर्घः भवति। सूत्रस्य अर्थः अस्ति ययादि सुप परे रहते अदन्तंग को दीर्घ हो। तो राम या अस्ति, अत्र ययादि सुप अस्ति या, तत्र दीर्घः भवेत्। परम् एवं चिन्त्यते अत्र सुप तु नास्ति। यद्यपि सुप आसीत् ङे, तस्य स्थाने या आदेशः। अत्र एवम् अस्ति, पाणिनेः परम्परायाम् अथवा समाजेपि एवं भवति, यदा गुरोः आमन्त्रणं क्रियते, गुरुः न गच्छति चेत् तस्य शिष्यः आगच्छति, तर्हि शिष्येन तथैव व्यवहारः भवति यथा गुरोः भवति, गुरुवदेव भवति स्थानी। तो तथैव अत्र एवं चिन्त्यते। परं सूत्रं नियमः भवति, कश्चन नियमः भवति, कथं सुप्तधर्मः अत्र आगच्छेत्। तो अत्र एतत् सूत्रम् आगच्छति स्थानिवदादेशो नल विधौ, आदेशः स्थानिवत् भवति, लेकिन अल मात्र विधि, न तु स्थानी अलाश्रय विधौ। वर्ण मात्र के स्थान में यदि कोई ऐसा काम करना हो तो स्थानिवत् विधि तत्र न प्रवर्तते, वर्णमात्र विधौ न भवति। एकवारम् अस्य चिन्तनम् एवं कृतं कि स्थानिवद् भाव का तात्पर्य स्थानी के जैसा भाव है। अत्र विशेष रूपेण चिन्तनीयम्। पहले स्थानी में हम जो भाव रखते थे वैसा ही भाव आदेश में भी रखना चाहिए, रखा जाता है।
क्योंकि आदेश स्थानी के स्थान पर स्थानी को हटाकर होता है। स्थानीवद भाव से स्थानी का स्थानित्व तो आदेश में भी हो जाता है। लोक व्यवहार में जैसे गुरु के बाद गुरु का स्थानापन्न व्यक्ति लगभग उसी प्रकार का अधिकार सम्मान आदि प्राप्त करता है। पिता के बाद पिता का स्थानापन्न पुत्र पिता के कतिपय अधिकार विशेष रूप से संपत्ति आदि में स्वतः ही अधिकारी हो जाता है। यहाँ केवल सामान्यतया कुछ प्रक्रियाएं हैं वो पूरी करनी पड़ती हैं। तो आदेश स्थानी जैसा होता है, लेकिन इस सूत्र में एक आ गया है अनल विधौ। आदेश स्थानीवद होता है, लेकिन कहाँ नहीं होता है ये भी सूत्र में कह दिया, अनल विधौ, है ना। स्थानीवदादेशो नल विधौ, स्थानीय आदेशवत होते हैं, न तो अल विधौ, अल विधि में नहीं होते हैं। तो अनल विधि में स्थानीना तुल्यम स्थानीवत, स्थानीय का जैसा होना अर्थात स्थानीय में जो गुण है वह गुण आदेश में भी आ जाए, स्थानीय को मानकर के होने वाले सारे कार्य आदेश को भी हो जाएं, किंतु यह कार्य अल विधि में नहीं होगा। अल विधि वर्ण मात्र विधि, अल में सभी वर्ण आ रहे हैं आपके, रस्व भी आपके जो न स्वर भी और व्यंजन भी। अल विधि का तात्पर्य अल प्रत्याहार है और अल को निमित्त मानकर होने वाली विधि किसी एक अल मात्र को, एक वर्ण मात्र को, वर्ण विशेष को निमित्त मानकर के होने वाली विधि में स्थानीवद भाव नहीं होगा। जैसे आप राम और या स्थिति में सुपिचा से दीर्घ करना है आपको, तो इस सूत्र से होने वाली जो दीर्घ विधि है सुपिचा यदि सुप परे रहते वो दीर्घ करेगा, तो इस सूत्र से सुपिचा से दीर्घ होने वाला जो दीर्घ करना है, तो इस सुपिचा से होने वाली दीर्घ विधि में सुप को निमित्त माना गया है। केवल एक वर्ण ना होकर वर्णों के समुदाय से बना प्रत्यय है राम ङे, तो ङे के स्थान में जो या आदेश हुआ है उस आदेश में ङे इस स्थानीय का जो सुप अर्थात सुप्त गुण था वह गुण आ जाएगा। वैसे केवल या यह आदेश सुप के अंतर्गत नहीं आता, फिर भी इस सूत्र से स्थानीवद भाव हो जाने से ङे में जो सुप्त था वह या में आ जाता है, या को सुप मान लिया जाता है। अतः सुपिचा इस सूत्र से यहाँ दीर्घ होकर के, जब दीर्घ होगा तो किसको होगा, सुपिचा से दीर्घ होगा इनके ययादि सुप परे रहते अजंत अंग को दीर्घ होगा। तो राम की इस यस्मात् प्रत्यय विदेश तदादि प्रत्ययंगम से राम की अंग संज्ञा की गई है। तो इस राम के जो अंग में अकार है, मकारोत्तरवर्ती अकार को दीर्घ होए रामाय यह बन जाता है। तो कहने का तात्पर्य यह है कि स्थानीवद आदेश और नल विधौ, जो स्थानीवद आदेश होते हैं लेकिन वर्ण मात्र में नहीं, अर्थात यहाँ ङे जो था वो वर्ण नहीं है, इसलिए उस ङे के स्थान में होने वाला जो या है वो स्थानीवद भाव हो जाएगा, और स्थानीवद भाव होने से उसको सुप मान लिया जाएगा। सुप्त धर्म होने से ययादि सुप या हो गया, उसके परे रहते अजंतंग राम के आकार को दीर्घ हो जाता है। तो रामाय इति सिद्धम रामाभ्याम इति साधितमेव रामेभ्यः इति साधनीयम्। रामेभ्यः राम शब्दस्य प्रातिपदिक संज्ञा कृता, प्रातिपदिक संज्ञानन्तरं चतुर्थी बहुवचन विवक्षायां भ्यस् इति आगतम्। तो राम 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 भ्यस् अत्र स्वरूपाणाम एक से एक विभक्तो इति सूत्रेण एक एव शिष्यते अन्ये लुप्यन्ते। तो राम भ्यस् हो गया इति जातम्, एतत् अत्र आगतम् बहुवचने झल्लेत्। किमस्ति सूत्रम, बहुवचने झल्लेत्। तो बहुवचने झल्लेत्, अत्र बहुवचने इति अस्ति सप्तम्यन्तं झलि और इत।
तो झल्येत्। तो अत्र किमस्ति? झलिति सप्तम्यन्तम्, एत इति प्रथमान्तम्। तो झल्येत्, तो झलिति तो बहुवचने झल्येत्। अत्र अर्थः अस्ति झलादि बहुवचन सुप परे रहते। झलादि बहुवचन सुप के परे रहते अदंत अंग के अंत में, अंत का जो स्थान है, अदंत अंग का अर्थात जो अकार है उसके स्थान पर एकार हो जाएगा। तो राम है और भ्यस है। अत्र राम भ्यस राम इत्यस्य किमस्ति? अनेन सूत्रेण केन? तत्र यस्मात् प्रत्यय विधिस्तदादि प्रत्ययिंगम इति सूत्रेण अंगसंज्ञायां सत्यां बहुवचने झल्येत्। अत्र राम इति अंगम, तस्य अकारः अस्ति, तस्य बहुवचने सुपि अतो अंगस्य ऐकारः। तो सुपि परतः झलादि सुप परे रहते। सुप विभक्ति कैसी हो? झल प्रत्याहार हो वर्ण जिसके आदि में, ऐसी जो सुप विभक्ति बहुवचन वाली। तो भा झकार झल प्रत्याहार्या गच्छति, अताकारस्य स्थाने एकारे कृते रामेभ्यस् सस्य रुत्वे विसर्गे कृते रामेभ्यः इति रूपं सिद्धं बहुवचने झल्येत्। अत्र एवं प्रश्नः आगच्छति सुपि किम्? अत्र बहुवचने झल्येत् इति सूत्रस्य अर्थः कृतः न जलादौ बहुवचने सुपि अतो अंगस्य एकारः। तो एकार होगा लेकिन सुप परे रहते होगा। सुप क्यों कहा? सुप ना कहते तो सुप इति किमर्थम? तो अस्य अभिप्रायः सुपि किं पचध्वम्। पचध्वम् अत्र बहुवचन संबंधी अस्ति ध्वम्। पच से पच धातु हो तो ध्वम् बहुवचने अस्ति। ताथाम झ था साथाम ध्वम्, तो पच ध्वम् इति कृतं। तो बहुवचनम् अस्ति। अत्र झलि अपि अस्ति, धकारः झलि प्रत्याहारे आगच्छति। अतः अजन्त अंग अस्ति पच, तत्रापि एत्वं स्यात् बहुवचने झल्येत्। परं सुपि यदा उक्तं तर्हि ध्वं सुपि न तिङ् आगच्छति, तिङि आगच्छति। तिङ् प्रत्याहारेषु अस्ति अयं, सुप् प्रत्याहारे न भवति, सुपादि विभक्तिषु न भवति। अतः सुपि इति उक्ते तत्र पचध्वम् इत्यत्र अस्माकं यदभीष्टं रूपम् अस्ति तत् जातं। नो चेत् तत्रापि एतस्य प्राप्तिः भवेत्। इदानीं वावसाने, वा अवसाने आगतम्। अवसाने झलां चरो वा, अवसाने झलां चरो वा, अवसाने झलां चरो वा। अवसाने अंतिमे ये झलाः, ये झल प्रत्याहारी वर्णाः अथवा चर प्रत्याहारी, झलां चरो वा अंतिमे यदि झल प्रत्याहारीयाः वर्णाः भवन्ति, चर प्रत्याहारीयाः वर्णाः भवन्ति। इदानीम् अस्माकं स्थितिः अस्ति रामात् तकारान्तम् अथवा रामात् दकारान्तम्। तत्र कथं भवति? अत्र एवं चिन्तनीयं। राम शब्दात् प्रातिपदिकात् पंचमी एकवचन विवक्षायां किम् आगच्छति? तो पंचमी एक विवक्षायां किम् आगच्छति? ङस्, ङसिभ्यां भ्यस्, तो ङसि आगच्छति। पंचमी एकवचन विवक्षायां ङसि आगच्छति। तत्र किं भविष्यति? तत्र पंचमी एकवचन विवक्षायां ङसि आगच्छति। तो राम ङसि इति जातम्। तो राम ङसि अस्ति। तो सूत्रमस्ति टा ङसि ङसामि नात्स्यः, टा ङसि ङसामि नात्स्यः। अत्र ङसि अस्ति तो ङसि स्थाने आत् भवति। किं भवति? आत् भविष्यति। तो आत् भवति चेत् राम आत् इति अस्ति। तो राम आत् इति जाति। तो राम आत् इत्यत्र अकसवर्णे दीर्घ इति सूत्रेण सवर्ण दीर्घे कृते राम इति जातं सामान्यतया। तो रामात् इति जाते सति सूत्रम् आगच्छति झलां जसो अन्ते।
झलां जसुवन्ते, अत्रापि एवमेव अस्ति, पदान्ते झलां जसस्यु। तो अत्र किमस्ति, तो तकारस्य स्थाने आत् इति आसीत् न, तकारान्तम् आसीत्, तत् तकारस्य स्थाने दकारे जस्त्वेन दकारे कृते तो रामात्। तो अत्र सूत्रम् आगच्छति वावसाने। किमस्ति सूत्रं? वावसाने। वावसाने इति सूत्रस्य अर्थः वा इति अव्ययपदम्, अवसाने इति सप्तम्यन्तं तु द्विपदमिदं सूत्रम्। तो अवसान परे होने पर झल के स्थान पर विकल्प से चर हो जाते हैं। तो रामात् इत्यत्र पूर्वं तो जलां जसो अन्ते इति सूत्रेण जस्त्वेन दकारे कृते रामादिति सिद्ध्यति, दकारान्तं सिद्ध्यति, परं सूत्रम् आगच्छति वावसाने। अवसाने झलां चरो वा, ये कहते हैं अवसान में, अंत में यदि झल है तो उसको चर विकल्प से होता है, एक बार होगा एक बार नहीं होगा। तो दकारस्य स्थाने चरत्वेन कृते तकारे कृते रामादिति तकारान्तं यदि न भविष्यति चेत् जलां जसवन्ते इति सूत्रेण जस्त्वेन रामात् रामाद् रामात् इति रूपद्वयं जातं। रामाभ्यां पूर्वमेव साधितं, रामेभ्यः साधितं रामस्य। किमस्ति? रामस्य। राम शब्दात् प्रातिपदिकात् षष्ठी एकवचन विवक्षायां ङस् इति आगतम्। किम् आगतम्? ङस्। तो रामस्य इत्यत्र षष्ठी विभक्तौ अत्र किम् आगच्छति? ङस् ओस् आम्, तो ङस् इति आगच्छति। तो राम ङस् इति जाते, अत्र किमस्ति? राम ङस् इति जाते सति तत्र किमस्ति? लसक्व तद्धिते इति सूत्रेण गकारस्य इत्संज्ञायाम् अनुबंध लोपे। तो राम सा इति जाते, तो राम ङकारस्य इत्संज्ञायां सत्यां, तो राम अस् किमस्ति? ङकारस्य लसक्व तद्धिते इति सूत्रेण इत्संज्ञा तस्य लोपायति, लोपे कृते अस् इति अवशिष्यते, राम अस् इति अस्ति, राम अस् इति जाते। तो टाङ्गसि ङसामि नात्स्या इति सूत्रमस्ति, टाङ्गसि ङसामि नात्स्या, तो ङस् को स्या इति आदेशः भवति। तो अस् इत्यस्य स्थाने अपि किं भविष्यति? टाङ्गसि ङसामि नात्स्या इति सूत्रेण विभक्ति संबंधी यदस्ति ङस् इत्याने अनुबन्धलोपे कृते सति अस् इति अवशिष्यते, तस्य अस् इत्यस्य इति आदेशे कृते रामस्य। तो रामस्य इति जाते, तो रामस्य इति रूपं सिद्ध्यति रामस्य, सामान्यमेव अस्ति। टाङ्गसि ङसामि नात्स्या इति सूत्रं स्मरणीयम्। अनेनैव प्रकारेण दीपकस्य हरीशस्य अनेनैव प्रकारेण एतत् सर्वाणि है न, अनेन प्रकारेण रूपसिद्धिः जायते। अग्रे आगच्छति ओसि च। इदानीम् अस्माकं रूपमस्ति रामयोः इति रूपसिद्धिः, रामयोः, रामयोः। तो राम इति शब्दात् प्रातिपदिक संज्ञा कृते, तदनन्तरं षष्ठी द्विवचन विवक्षायाम् ओस् इति आगतं। तो राम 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 ओस् स्वरूपाणाम् एक शेष एक विभक्तो इति सूत्रेण एक एव शिष्यते, अतः राम ओस् इति जातं, राम ओस् इति जातम्। इदानीं राम ओस् इति जाते सति सूत्रं किम् आगच्छति? तो ओसि च। किमस्ति सूत्रम्? ओसि च। तो ओसि च, ओसि इति सप्तम्यन्तं च इति अव्ययपदम्। अस्य अर्थः कः? अतोङ्गस्य इकारः, अतोङ्गस्य इकारः। ओसि च इति सूत्रं किं करोति? अतोङ्गस्य अदन्त अंग को एकार करता है। तो कदा करोति? तो ह्रस्व अकारांत अंग के ओस के परे रहने पर अकार के स्थान पर एकार आदेश होता है। ओसी च, ओस परे रहते,
तो अत्र ओस् विभक्ति अस्ति यदन्तङ्ग अस्ति यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गम् अनेन सूत्रेण राम इत्यस्य अंगसंज्ञायां सत्यां राम इति अंग अस्ति अदन्तङ्ग अस्ति तस्मात् परे ऊस् अस्ति अतः अकारस्य स्थाने एकारः भविष्यति। तो रामे ऊस् किं जातं रामे ऊस् एचो अयवायावः इति सूत्रेण अयादेशे कृते अत्र अयादेशः कथं भवति यकारान्तं भवति अकारान्तं न भवति अतः यकारे उकारेण तत्र संयोगे कृते रामयोस्य ऋत्वे विसर्गे रामयोः इति रूपसिद्धिः। अनेनैव प्रकारेण रामाणां किं करणीयम् अस्माकम् अग्रे किमस्ति रामाणां तो राम शब्दात् प्रातिपदिकात् षष्ठी बहुवचन विवक्षायां ngस ओस आम इति विभक्ति तो राम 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 आम स्वरूपाणाम एक शेष एक विभक्तौ इति सूत्रेण एक एव शिष्यते अतः राम आम इति स्थिति अस्ति राम आम इति स्थिति अस्ति। तो राम आम इति स्थितौ किमस्ति सूत्रम् आगच्छति ह्रस्वनद्यापो नुट् किमस्ति ह्रस्वनद्यापो नुट् तो ह्रस्वनद्यापो नुट् इति अस्ति। तो ह्रस्वश्च नदी च आप च तो ह्रस्वनद्याप तस्मात् ह्रस्वनद्यापः तो ह्रस्वनद्यापः पंचम्यन्तम् अग्रे नुट् इति प्रथमान्तं द्विपदं सूत्रम्। तो ह्रस्वश्च नदी च और आप च ह्रस्वश्च नदी च आप च तो ह्रस्वनद्यापः नुट् ह्रस्वन्त ह्रस्वान्त ह्रस्वान्तान्नद्यन्तादावन्ताच्चाङ्गात् परस्य आमो नुडागमः। अनेन सूत्रेण नुट् आगमः भवति न तु आदेशः आगमः मित्रवत्। तो आगम ह्रस्व अकारांत से परे या ह्रस्वन्तात् ह्रस्व से परे और नद्यंत नदी संज्ञक से परे और आवंत से परे है ना जो है जो भी विभक्ति है अर्थात जो आम है उस आम को नुट का आगम होता है। तो नुट टित है इसलिए आद्यंत टकित टित होने से आम के आदि में आ बैठेगा अनुबंध लोप हो करके राम न आम ये बच गया राम न आम इति ह्रस्व नद्यापो नोट इस सूत्र का अर्थ हो जाएगा ह्रस्वांत अंग और नद्यंत अंग और आवंत अंग। तो राम की रस्मात् प्रत्यय विदेशदादि प्रत्ययंगम इति सूत्रेण अंग संज्ञा भवत्येव अंग संज्ञायां सत्यां ततः ह्रस्व नद्यापो नोट इति सूत्रेण ह्रस्वन्त ह्रस्वन्तात् तो ह्रस्वन्त अस्ति राम अंगात् ह्रस्वन्त अंगात् ह्रस्वन्तात् अंगात् परस्य आम स्थान आमः आम आमः नुडागमः भवति आम को नुडागम होगा। तो आमः नुडागमः भवति चेत् नुट् आमतः पूर्वम् आगमिष्यति। तो ह्रस्वान्त अंग अस्ति राम तस्मात् परे अस्ति तस्मात् परम् अस्ति आम आमः नुडागमः भवति चेत् आमतः पूर्वं भवति। तो राम न आम अथवा अनुबंध लोपे कृते राम न आम संयोगा भवति चेत् राम नाम अत्र सूत्रम् आगच्छति नामी किं सूत्रमस्ति नामी अजन्ताङ्गस्य दीर्घः एतत् सूत्रं कथयति अजन्त अंग को दीर्घ होता है। तो अजन्त अंग राम अस्ति तस्य दीर्घः भविष्यति नामी परतः कदा भवति नामी परतः। तो नामी परे अस्ति एव अतः अजन्ताङ्गस्य दीर्घः भवति नामीति सप्तम्यन्त्यम् एकपदमेव सूत्रमस्ति। अत्र किमस्ति तत्र नाम के परे होने पर अजंत अंग को दीर्घ होता है। तो अजंत अंग को दीर्घ हो जाएगा। तो अजंत अंग अस्ति राम इत्यस्य अकारः तस्य स्थाने दीर्घे कृते रामानाम् अतः परम सूत्रम् आगच्छति
अट्कुप्वाङ् नुं व्यवायेपि। किं सूत्रमस्ति? अट्कुप्वाङ् नुं व्यवायेपि। तो रेफ अस्ति राम इत्यत्र आदौ एव रेफ, ततः परं नकारः अस्ति, नाम इत्यत्र नकारः, मध्ये अस्ति, तर्हि एतेषां व्यवधानं मान्यम् अस्ति। एतेषां व्यवधाने सत्यपि नकारस्य स्थाने नकारः भवति। येषां व्यवधाने अपि रेफ नकारयोः मध्ये एते वर्णाः यदि आगच्छन्ति तदापि नकारस्य नकारः भवति। ते के? ते सन्ति अट्, कवर्ग, आङ्, नुम्, एते सन्ति। अत्र अट् अस्ति, रेफात् परम् आकारः, मकारः पवर्गे अस्ति, पुनः मकारात् परम् आकारः अस्ति, अट् प्रत्याहारे आगच्छति। अतः एतेषां सत्यपि, एतेषां वर्णानां सत्यपि रेफं निमित्तीकृत्य नकारस्य स्थाने अट्कुप्वाङ् नुं व्यवायेपि इति सूत्रेण नकारे कृते रामाणाम् इति रूपसिद्धिः। तथैव अग्रे यामः रामे। अत्र किमस्ति? रामे। तो राम शब्द प्रातिपदिक संज्ञायां सत्यां, ततः परं सप्तम्यैकवचन विवक्षायां ङी इति आगतम्। किम् आगतम्? राम ङी इति आगतम्। राम ङी। तो राम ङी इत्यत्र आगतम्। तो राम अनुबन्ध, अत्र ङी इत्यत्र अनुबन्धलोपे कृते लशक् वतत्तिते इति सूत्रेण ङकारस्य संज्ञायां सत्यां। तो किमस्ति? तो राम ई इति अवशिष्यते। राम ई इति अवशिष्यते। अत्र आद्गुणा इति सूत्रेण गुणे कृते रामे इति सिद्ध्यति। तथैव बाल, तथैव अस्माकं रूपसिद्धिः सञ्जायते रामे। अनेन प्रकारेण रामयोः पूर्वमपि सिद्धम्। इदानीम् आगच्छति रामेषु। किमस्ति? रामेषु। रामशब्दात् प्रातिपदिकात् सप्तमी बहुवचन विवक्षायां किमस्ति? नी ओ सुप्। सप्तमी बहुवचन विवक्षायां सुप् विवक्षा सुप् अस्ति। अनुबन्धलोपे कृते पकारस्य संज्ञा तस्य लोपायति लोपे राम सु इति अस्ति। राम सु इति अस्ति। तो राम सु इत्यत्र राम इति तत्र एवमस्ति, राम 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 सु, परं स्वरूपाणाम् एक शेष एक विभक्तौ इत्यनेन एक एव शिष्यते। तो राम सु इत्यवस्थायां किमस्ति? राम इति इत्यस्य अङ्गसंज्ञायां सत्यां सूत्रम् आगच्छति सुपि च। किमस्ति सूत्रम्? सुपि च। अत्र अनेन किं भविष्यति? सुपि च इति सूत्रेण किं भविष्यति? एत्वं भविष्यति। किं कथयति? ययादौ सुपि च इति सूत्रेण दीर्घे सुपि अस्ति, अत्र राम सु अस्ति। अत्र कथम् अस्ति चिन्त्यताम्। अत्र राम सु इति स्थितौ यद्यपि राम सु अस्ति, अत्र किं भवेत्? तत्र पूर्वम् आगच्छति राम सु इत्युक्ते रामेषु इति अस्माकम् अस्ति रूपसिद्धिः। तत्र अस्माकं किमस्ति? तत्र प्रयोगदिशा वयं पश्यामः चेत् रामेषु इत्यत्र रामेषु, अत्र सुप इत्यत्र पकारस्य इत्संज्ञायां तस्य लोपः इति लोपे कृते तत्र आसीत् न एकं सूत्रं। तो रामसु इति जातं। रामस्य इत्यस्मात् प्रत्यय तदादि प्रत्ययम् अङ्गसंज्ञायां सत्यां, परन्तु रामसु अस्ति। एकं सूत्रमस्ति बहुवचने झल्लेत्। किमस्ति? बहुवचने झल्लेत्। बहुवचने झलादि बहुवचन परे रहते, विभक्ति कैसी हो? झलादि हो। तो सु अत्र किमस्ति? झलादि अस्ति न वा?
झल् प्रत्याहारे सकारः गच्छति, अतः झलादि इति सत्यां बहुवचने झल्येत् इति सूत्रेण बहुवचन विभक्ति अस्ति, सुप् सप्तमी बहुवचने अस्ति, अतः अकारस्य यदङ्गम् अस्ति तस्य स्थाने अकारस्थाने एकारे कृते रामे इति जाते सु तत्र अग्रिम ततः परं रामे सु इति दन्तशकारः अस्ति। अत्र सूत्रमागच्छति आदेशप्रत्ययोः इणकुभ्यां परस्य अपदान्तस्य आदेशस्य प्रत्ययावयवस्य यः सः तस्य मूर्ध्न्यादेशः आदेशप्रत्ययोः इति सूत्रमागच्छति। अत्र किमस्ति? आदेशश्च प्रत्ययश्च इति आदेशप्रत्ययौ, आदेशश्च प्रत्ययश्च इति आदेशप्रत्ययौ। तदर्थम् आदेशप्रत्ययौ तयोः आदेशप्रत्यययोः तो आदेशः कस्य प्रत्ययः न? आदेशप्रत्यययोः आदेशश्च प्रत्ययश्च, अर्थात इन प्रत्याहार और कवर्ग के से परे जो अपदांत आदेश रूप सकार या प्रत्ययावयव जो सकार, उसके स्थान पर मूर्धन्य वर्ण आदेश होता है। वो सा कैसा होना चाहिए? कथम सकारः भवेत् सः? तो आदेश संबंधी सकारः अथवा प्रत्ययावयवस्य। तो इणकुभ्यां परस्य इण प्रत्याहारे ये वर्णाः कूकवर्गात् परम्, तो इण प्रत्याहार संबंधी वर्णाः अथवा कवर्गीयाः वर्णाः ततः परं यः प्रत्ययावयवः सकारः अथवा आदेशस्य सकारः तस्य स्थाने मूर्ध्न्यादेशः भवति। तो रामेषु अत्र सकारः दन्तसकारः कीदृक्सकारः? स अत्र प्रत्ययावयव सकारः। अतः राम शब्दात् किं भवति? बहुत्व विवक्षायां सुप्रत्यये कृते अनुबन्धरूपे रामसु इत्यत्र बहुवचने जल्येत् इत्यनेन एत्वे कृते रामेषु वत्र आदेश प्रत्ययोः इणकवर्गाभ्यां परस्य सस्य सः कीदृक् प्रत्ययावयवः सः अथवा आदेश संबंधी सः सकारः तस्य स्थाने मूर्धन्य वर्णः सकारः भवति। तो अत्र इण किमस्ति? इण एकारः अस्ति रामे इत्यत्र, तस्मात् परम् अस्ति प्रत्ययावयव सकारः, तस्य स्थाने मूर्ध्न्यादेशे कृते रामेषु इति रूपं सिद्ध्यति। अनेनैव प्रकारेण कृष्णादयोऽप्यदन्ताः, अनेनैव प्रकारेण रामः रामौ रामाः, रामं रामौ रामान्, रामेण रामाभ्यां रामैः, रामाय रामाभ्यां रामे, रामाय रामाभ्यां रामेभ्यः, रामात् रामाद् रामाभ्यां रामेभ्यः, रामस्य रामयोः रामाणां रामे रामयोः रामेषु, हे राम हे रामौ हे रामाः। अनेनैव प्रकारेण देवः देवौ देवाः, कृष्णः कृष्णौ कृष्णाः इत्यादयः भविष्यन्ति। इदानीम् अस्माकं रामशब्दस्य सिद्धिः सञ्जातः। अत्र एकः श्लोकः अस्ति यत्र राम इति पदे राम शब्दस्य सर्वासु विभक्तिषु प्रयोगः दृश्यते। सर्वे स्मरन्ति जानन्ति, बहु प्रसिद्धः अयं श्लोकः।
रामो राजमणिः सदा विजयते। रामं रमेशं भजे, रामेणाभिहता निशाचरचमू। रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। हे राम मामुद्धर। अस्तु सत्यमुक्तं रामरक्षास्तोत्रे अयं श्लोकः अस्ति। बहु शोभनं। भवतां सर्वेषां संस्कृतालवानां संस्कृतनिष्ठानां सुधीनां विज्ञाः ये सन्ति तेषां संस्कृतेः गोरक्षणतत्पराणां सर्वेषां विदुषां छात्राणां शिक्षकाणां अस्मिन् चर्चासत्रान्ते सर्वेषां स्वागतं। सर्वेभ्यो नमो नमः। सर्वेभ्यः शुभकामनाः। सर्वे स्वस्थाः तिष्ठन्तु, उत्साहिनो भवन्तु। संस्कृतशिक्षानिमित्तं समाजे गच्छन्तु। यत् स्वीयान् बालान् संस्कृतं पाठयन्तु। संस्कृतज्ञाः कथमपि संस्कारभूताः भवितुमर्हन्ति। अतः अस्माकम् एतदपि दायित्वमस्ति। आगामी सत्रे अधिकाधिकानां छात्राणां संस्कृतक्षेत्रे कथं प्रवेशः भवेत्। यतोहि संस्कृतं जनभाषा, लोकभाषा पूर्वं प्राक्तनम् आसीत्, परम् इदानीं कथमस्ति। यद्यपि भवतां प्रयासेन अनवरतं संस्कृतं जनभाषा लोकभाषा जायमाना अस्ति, इतोपि अधिकम् अस्माकं प्रयासः अपेक्षते। अतः सर्वे विनिवेद्यन्ते यत् प्रयासरताः भवन्तु, संस्कृतं प्रति छात्रान् प्रेषयन्तु, समाजम् अभिमुखीकुर्वन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। हरि ओं तत्सत्। हरि ओं तत्सत्। हरि ओं तत्सत्।